गणाधीशो गुणाधीशो विद्यानिधिर्विनायकः कार्यारम्भे सदा तस्मै गणेशाय नमो नमः। अथ श्रीरामरक्षा। अथ श्रीरामकवचम्। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिञ्जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिञ्जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिञ्जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिञ्जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः। पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः।
जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सख्थिनी हनुमत्प्रभुः ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः पादो बिभीषणश्रीदः पातु रामोऽखिलं वपुः राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सख्थिनी हनुमत्प्रभुः ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः पादो बिभीषणश्रीदः पातु रामोऽखिलं वपुः राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सख्थिनी हनुमत्प्रभुः ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः पादो बिभीषणश्रीदः पातु रामोऽखिलं वपुः राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सख्थिनी हनुमत्प्रभुः ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः पादो बिभीषणश्रीदः पातु रामोऽखिलं वपुः राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशकटी पातु सख्थिनी हनुमत्प्रभुः ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत् पातु जङ्घे दशमुखान्तकः
पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम्। शिरो मे राघवः पातु भालं दशरथात्मजः। कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुति। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्निजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशकटी पातु सक्थिनी हनुमत्प्रभुः। ऊरूरघूत्तमः पातु रक्षकुलविनाशकृत्। जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः। पादो विभीषणश्रीदः पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्। स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुम् अपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति।
जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः वज्रपाञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षाम् इमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः इति श्री सीतारामचन्द्रार्पणमस्तु। नमस्कार। प्रस्तुतकर्ता वैद्य ऋषिकेश बाळकृष्ण मेहत्रे। मोबाईल नंबर 9422016871। आमची वेबसाईट www.mehtre.ayurveda.com। आमचं यूट्यूब चॅनल www.youtube.com/mehtre ayurved/। नमस्कार।